अथ दशमोऽध्यायः। ऋषय ऊचुः सूदपूर्वं त्वया प्रोक्तं व्यासेनामिद तेजसा कृत्वा पुराणमखिलं शुकायाध्यापितं शुभं व्यासेन तु तपस्तप्त्वा कथम् उत्पादितः शुकः विस्तरं ब्रूहि सकलं यच्छ्रुतं कृष्णतस्त्वया। सूत उवाच प्रवक्ष्यामि शुकोत्पत्तिं व्यासात् सत्यवतीसुतात् यथोत्पन्नः शुकः साक्षात् उद्योगिनां परवो मनिः मेरुशृङ्गे महारम्ये व्याससत्यवतीसुतः तपश्चच्चरसूत्यग्गम् पुत्रार्थं कृतनिश्चयः जवन्नेकाक्षरं मन्त्रं वाग्बीजं नारदाश्रुतं ध्यायन् परां महामायां पुत्रकामस्तपोनिधिः अग्निर्भूमेस्तदा वायोरन्तरिक्षस्य चाप्ययं वीर्येण संविदः पुत्रो मम भूयादिति स्मः। अतिष्ठत् गताहारः शतसंवत्सरं प्रभुः आराधयन् महादेवं तदैव च सदाशिवं शक्तिः सर्वत्र पूजेति विचार्यच्च पुनः पुनः अशक्तो निन्द्यते लोके शक्तस्तु परिपूज्यते यत्र पर्वतशृङ्गे वै कर्णिकारवनाद्भुते क्रीडन्ति देवता सर्वे मुनयश्च तपोधिकाः आदित्या वसवो रुद्रा मरुदश्चाश्विनौ तथा वसन्ति मुनयो यत्र ये चान्ये ब्रह्मवित्तमाः तत्र हेमगिरे शृङ्गे सङ्गीतध्वनिनादिते तपश्चच्चार धर्मात्मा व्याससत्यवतीसुतः ततोऽस्यत्तेजसा व्याप्तं विश्वं सर्वं सचराचरम् अग्निवर्णा जडा जाता पाराशर्यस्य धीमतः ततोऽस्यत्तेज आलक्ष्य भयमापश्यजीपतिः तुरासाहं तदा दृष्ट्वा भयत्रस्तं श्रमातुरम् उवाच भगवान् रुद्रो मखवन्दं तदा स्थितं कथमिद्रान्त्यभीदोऽसि किं दुःखं ते सुरेश्वर। शङ्कर उवाच अमर्षो नैव कर्तव्य तापसेषु कदाचन तपश्चरन्ति मुनयो ज्ञात्वा मां शक्तिसंयुधं न त्वेतेऽहमिदमिच्छन्ति तापसा सर्वदैव हि इत्युक्तवचनः शक्र उमाज वृषध्वजम् कस्ता तपस्यति व्यासः कोर्तस्य मनोगतः शिव उवाच पराशर्यस्तु पुत्रार्ति तपश्चरति दुश्चरं पूर्णवर्षशतं जातं ददामृद्यसुदं शुभम् इत्युक्त्वा वासवं रुद्रो दयया मुदिताननः। सूत उवाच गत्वा ऋषिसमीपं तु तमुवाच जगद्गुरुः उत्तिष्ठ वासवी पुत्र पुत्रस्ते भविता शुभः सर्वतेजोमयो ज्ञानी कीर्तिकर्ता तवानकः अखिलस्य जनस्यात्र वल्लभस्ते सुदः सदा भविष्यति गुणैः पूर्णः सात्विकैः सत्यविक्रमः तदा कर्ण्यवचश्लक्ष्णं कृष्णद्वैपायनस्तदा शूलपाणिं नमस्कृत्य जगामाश्रमात्मनः स गत्वाश्रममेवाशु बहुवर्षश्रमातुरः अरणीसखितं गुह्यं ममन्थाग्निं चिकीर्षया मद्दनं कुर्वदस्तस्य चित्ते चिन्ताबरस्तदा प्रादुर्बभ्रूव सहसा सुतोत्पत्तौ महात्मनः मन्थानारणि संयोगात् मन्थनादः समुद्भवः पाकवकस्य यदा तत्त्वत् कथं मे स्यात् सुदोद्भवः पुत्रारणिस्तु विख्याता सा ममाद्यन्न विद्यते तरुणीरूपसम्पन्ना कुलोत्पन्ना पतिव्रता कथं करोमि कान्तां च पादयो शृङ्गला समां पुत्रोत्पादनदक्षां च पातिव्रते सदा स्थितां पतिवत्राभिदक्षाभिरूपवत्यभिकामिनी सदा बन्धनरूपा च स्वेचा सुखविदायिनी शिवोऽपि पर्वते नित्यं कामिनी पाशसंयुधः कथं करोम्यहं चात्र दुर्घटं च गृहाश्रमम् एवं चिन्तयतस्तस्य कृताची दिव्यरूपिणी
प्राप्ता दृष्टिपदं तत्र समीपे गगने स्थिता तां दृष्ट्वा चञ्चलापाङ्गीं समीपस्तां वराप्सरां पञ्चबाणपरीताङ्ग सूनामाश्रितधृतव्रतः चिन्तयामास च तदा किं करोमद्य कङ्गडे धर्मस्य पुरतः प्राप्ते कामभावे दुरासदे अङ्गीकरोमि यद्येनं वञ्चनार्थमिहागदां हसिष्यन्ति महात्मानः तापसा मां तु विह्वलं तपस्तपत्वा महाघोरं पूर्णवर्षशतं त्विह दृष्ट्वाप्सरां च विवशः कथं जातो महातपाः कामं निन्दापि भवतु यदि स्यादकुलं सुखं गृहस्थाश्रमसम्भूतं सुखदं पुत्रकामदं स्वर्गर्धं च तदा प्रोक्तं ज्ञानिना मोक्षदं तदा न भविष्यति तन्नूनम् अनया देवन्यया नारदा च मया पूर्वं श्रुतस्मिति कदानगं यदोर्वशीशवो राजा पराभूतपुरूरुव इति श्रीदेवी भागवते प्रथमस्कन्धे दशमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।